संस्कृत विश्वविद्यालयस्य श्री रघुनाथ कीर्ति परिसरे एते छात्राः सन्ति शास्त्रीय द्वितीय वर्षीयाः छात्राः। एते छात्रा इदानीं वैयाकरण सिद्धांत कौमुद्यां समास प्रकरणस्य अध्ययनं कुर्वन्तः सन्ति। तत्र समास प्रकरणे अव्ययीभाव समास प्रकरणं पठितम्, अथ च तत्पुरुष समासः इदानीं प्रचलति। शास्त्राणां रक्षणाय अयं वस्तुतः प्राच्याचारः वर्तते, किन्तु इदानीं नवाचारत्वेन परिगण्यते। अस्यां श्रृङ्खलायां ये छात्राः अत्र भवन्ति ते अस्माकं यः पाठः पाठितः इतः पूर्वं तस्य पाठस्य पङ्क्तीनां सूत्राणां प्रयोगाणां च स्पष्टीकरणम् इत्युक्ते विषय प्रतिपादन क्षमता विषयस्य प्रतिपादनम् एते समेपि छात्राः करिष्यन्ति। अनेन शास्त्राणां रक्षणं भविष्यति इति अस्माकं कुलपतीनां निदेशक महोदयानां च एतादृशः अभिलाषः अस्ति। व्याकरण विषये तत्पुरुष समास मध्ये एकं प्रसिद्धं सूत्रं वर्तते। द्वितीय श्री तृतीय पतित गदात्यस्त प्राप्त आपन्नेः अस्य सूत्रस्य व्याख्यां करोमि। सर्वप्रथम पदच्छेदः द्वितीय इति प्रथम विभक्ति एकवचनं, श्रीतः अतीतः पतितः गतः अत्यस्त प्राप्त आपन्नेः इति तृतीय विभक्ति बहुवचनं। सूत्रार्थः द्वितीयान्तं श्रीतादि प्रकृतिकैः सुबन्तैः सह वा समस्यते स च तत्पुरुषः। श्रीतः अतीतः पतितः गतः अत्यस्त प्राप्त आपन्नः एतैः सुबन्तैः सह तत्पुरुष समास एतैः सुबन्तैः सह तत्पुरुष समासः भवति। अत्र तत्पुरुष मध्ये भवद्भिः दृष्टं प्रथमान्तस्य समासः केन अथवा कैः सह भवति इति नैव उक्तं, किन्तु द्वितीयान्तस्य समासः केन अथवा कैः सह भवति इति स्पष्टतया निर्दिष्टम्। अत्र तत्पुरुष समासे प्रथमान्तस्य समासः नास्ति, अत्र तु द्वितीयान्तस्य समासः आगच्छन्तु। प्रथम उदाहरणं सिद्धं कुर्मः। कृष्ण श्रीतः इत्यस्य लौकिक विग्रह वाक्यम् अस्ति कृष्णं श्रीतः। अलौकिक विग्रह वाक्यम् अस्ति कृष्णम् अं श्रीतः। प्रातिपदिक संज्ञा प्रातिपदिकत्वाद् विभक्ति लोपः। अस्य अवस्थायाम पूर्व प्रयोगः कस्य करणीयः? यस्य उपसर्जन संज्ञा तस्य पूर्व प्रयोगः। उपसर्जन संज्ञा विधायकं सूत्रम् अस्ति प्रथमानिर्दिष्टं समास उपसर्जन। सूत्रार्थः समासशास्त्रे उपसर्जन संज्ञा प्रथमानिर्दिष्टं समासशास्त्रे प्रथमानिर्दिष्टं समास उपसर्जन संज्ञा स्यात्। कृष्णं श्रीतः इत्यत्र भवद्भिः दृष्टं द्वितीय इति प्रथम विभक्ति एकवचनं, श्रीतः अतीतः पतितः गत अत्यस्त प्राप्त आपन्नेः इति तृतीय विभक्ति बहुवचनं। प्रथम इति पदेन निर्दिष्टम् अस्ति द्वितीय इति, अतः द्वितीय इति पदेन निर्दिष्टम् अस्ति कृष्णः शब्दः, अतः कृष्ण शब्दस्य पूर्वप्रयोगः भवति कृष्णः श्रीत इति स्थितिः। पुनः प्रातिपदिक संज्ञा प्रातिपदिकत्वात् सुविभक्ति उकारस्य उपदेशजनुनासिक इत्यनेन संज्ञा लोपः। ततः सचजुषुरु इत्यनेन रुत्वः। पुनः उकारस्य संज्ञा लोपः, अवसान संज्ञा तथा खर्वसानयोर् विसर्जनीय इति सूत्रेण विसर्गः कृष्ण श्रीतः इति रूपं सिद्ध्यति। तत्र समर्थः पदविधि इति नाम्नः सूत्रस्य व्याख्यानं ददामि। समर्थः पदविधि इत्यत्र द्विपदात्मकम् इदं सूत्रं वर्तते। समर्थः पदविधि विधीयते इति विधि पदस्य विधि पदविधि। तत्र समर्थः इति किम् एतावत् प्रश्नानि सन्ति, अहं तस्य उत्तरं ददामि। तत्र समर्थः इति पदसम्बन्धीयो विधिः स समर्थः आश्रितो बोध्यः इति वृत्तिः अस्ति तत्र व्याकरणसिद्धान्तकौमुदी मध्ये। किन्तु उच्चस्वरेण समर्थः इति पदः अत्र समर्थाश्रितो लाक्षणिका इति भावः। अत्र समर्थः द्विविधं वर्तते, अपेक्षालक्षणम् एकार्थीभावलक्षणम् इति। अपेक्षालक्षणम् इति स्वार्थपर्यवसायिनः आकाङ्क्षादिवशाद्य परस्परान्वयः अपेक्षाविधं सामर्थ्यम्। अत्र इत्यस्य उदाहरणम् अस्ति राज्ञः पुरुषः। अत्र राज्ञः इति पदस्य पुरुष इति पदे अन्वयः अस्ति, सम्बन्धः अस्ति, तर्हि अत्र व्यपेक्ष भावसामर्थ्यं सम्बन्धविशेषः। तत्र भार्या राज्ञा पुरुषो देवदत्तस्य इति पदे अनन्तं करोमि। तत्र एकार्थीभावसामर्थ्यं प्रक्रियादशायां प्रथक्त्वेन प्रत्येकमर्थवत्वेन प्रक्रियादशायां तु प्रत्येकमर्थत्वेन पृथग्रहीतानां पदानां समुदायशक्त्या विशिष्टैकार्थप्रतिपादकता रूपम्। एवं वदतु। सामर्थ्ये सति एव समासः भवति सर्वत्रापि। इदानीं शृणोतु, इदानीम् अहं प्रश्नं पृच्छामि। अस्ति मम पार्श्वे। सामर्थ्ये सति एव समासः भवति। विपेक्षाविधं सामर्थ्यं कुत्र भवति? एकार्थी भावरूपात्मकं सामर्थ्यं कुत्र भवति? अत्र व्यपेक्षा रूपात्मकं सामर्थ्यं यतोहि राज्ञः पुरुषः इत्यत्र परस्परः सम्बन्धः वर्तते। एवं वक्तव्यं, व्यपेक्षाविधं सामर्थ्यं वाक्येषु भवति। व्यपेक्षाविधं सामर्थ्यं वाक्येषु भवति, एकार्थी भाव सामर्थ्यं पदेषु भवति। एकार्थी भाव सामर्थ्यं पदेषु भवति।
अच्छा, कस्य केन पदेन सह सामर्थ्यं वर्तते न वा वर्तते इति कथम् अस्माभिः परीक्षणीयम्? यतोहि अत्र उदाहरणम् अस्ति भार्या राज्ञः पुरुषो देवदत्तस्य। अत्र उभयोः पदयोः अन्यत्र अन्यत्र अन्वयः वर्तते। इत्युक्ते तत्र परस्पर आकाङ्क्षितानां पदानामेव समासः भवति। यत्र च आकाङ्क्षा पदयोः परस्परम् आकाङ्क्षा आसक्तिः अथ च योग्यता अस्ति तदा एव समासः भवति। तो समास सर्वत्रापि समासे सामर्थ्यं भवति। सामर्थ्ये सत्यपि सामर्थ्ये सत्येव समासः भवति। ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते सर्वान् गुरून् नमस्कृत्य अहम् अद्य सप्तमी तत्पुरुष समासस्थ सूत्रमेकं ध्वाङ्क्षेण क्षेपे इति व्याख्यास्यामि। ध्वाङ्क्षेण इति तृतीयान्तं पदं, क्षेपे इति सप्तम्यन्तं पदम्। अत्र सुबामन्त्रिते पराङ्गवत् स्वरे इति सूत्रतः सुप् इति पदस्य अनुवृत्तिः, प्राकडारात् समासः इति सूत्रतः समासः इति पदस्य अनुवृत्तिः, सह सुप इति सूत्रे सह सुप इति उभयोः पदस्य अनुवृत्तिः तथा सप्तमी शौण्डैः इति सूत्रतः सप्तमी इति पदस्य अनुवृत्तिः तथा तत्पुरुषः इत्यस्य अधिकारः, विभाषा इत्यस्यापि अधिकारः। अस्य अर्थः भवति सप्तम्यन्त समर्थसुबन्तस्य ध्वांशवाचिना सह समासः भवति, विकल्पेन समासः भवति, सतत्पुरुषः तथा निन्दायाम् अयं समासः भवति। कौमुदीस्थ मूलार्थः ध्वांशवाचिना सह सप्तम्यन्त ध्वांशवाचिना सह समस्यते सतत्पुरुषः। ध्वांशवाचिना च सप्तम्यन्तं समर्थसुबन्तं समस्य। क्षेपे इत्युक्ते निन्दायाम्। अस्य उदाहरणः अस्ति तीर्थध्वांशः अस्य अलौकिकं विग्रहवाक्यं, तीर्थे ध्वांश इव अस्य अलौकिकं विग्रहवाक्यं, तीर्थनि ध्वांशसु अस्मिन् समुदायस्य अस्य समुदायस्य ध्वांक्षेण क्षेपे इति सूत्रेण समासः तथा समासत्वात् कृतद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा, प्रातिपदिकत्वात् सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपोर्लुक् तथा तीर्थध्वांश इति स्थिते तीर्थध्वांश इति स्थिते उपसर्जन संज्ञा भवति। सप्तमी सूत्रे इदं सूत्रे अस्मिन् सूत्रे सप्तमी इति पदस्य अनुवृत्ति भवति। सप्तमी इति प्रथमान्तं पदं, प्रथमा इति पदेन निर्दिष्टः अस्ति तीर्थः, तीर्थे अस्ति। तीर्थ इत्यस्य प्रथमा निर्दिष्टं समासोपसर्जनम् इति सूत्रेण उपसर्जन संज्ञा भवति, तर्हि तस्य उपसर्जनं पूर्वम् इति सूत्रेण पूर्वप्रयोगः तथा तीर्थध्वांश इति स्थिते एकदेश विकृतमन्यवत् इति न्यायेन पुनः प्रातिपदिकसंज्ञा, प्रातिपदिकत्वात् सुबुत्पत्तिः, सु इत्यस्य उकारस्य इत् संज्ञा तथा स इति अवशिष्टं, स इत्यस्य ससुसरु इति सूत्रेण रुत्वा रु इत्यस्य उपदेशजनुनासिके इति सूत्रेण उकारस्य इत् संज्ञा, तै अवसान र इत्यस्य खरावसानः विसर्जनीय इति सूत्रेण विसर्गः, तर्हि तीर्थध्वांश इति रूपं सिद्धम्। अरे वाह, साधु साधु। चलो वदतु। वैयाकरण सिद्धांत कौमुदी इति ग्रन्थस्य तत्पुरुष समासस्य एकः सूत्रः वर्तते। एकं सूत्रं वर्तते। पूर्व सदृश समोनार्थ कला निपुण मिश्रलक्षणे एकपदात्मकम् इदं सूत्रम्। अस्मिन् सूत्रे इतरेतर द्वन्द्व समासः वर्तते। तस्य विग्रहः अस्ति पूर्वश्च सदृशश्च मश्च कलहश्च निपुणश्च मिश्रश्च लक्षणश्च तैः पूर्व सदृश समोनार्थ कला निपुण मिश्रश्च लक्षणाः। अस्मिन् सूत्रस्य अर्थः तैः इति उक्तं तदा सलक्षणैः इति वक्तव्यम्। अस्मिन् सूत्रस्य अर्थः अस्ति तृतीयान्त समर्थ सुबन्तेन पूर्व सदृश सम ऊनार्थ कलह निपुण मिश्र लक्षण तैः सह समस्यते। पूर्वस्य उदाहरणम् अस्ति मासपूर्वः, अर्थात एक मास पूर्व जन्म। अस्य लौकिकः विग्रहः अस्ति मासेन पूर्वः, तस्य अलौकिकं विग्रहः अस्ति मासा पूर्वसु पूर्व सदृश समोनार्थ कला निपुण मिश्र लक्षणे इति सूत्रेण समासे कृते तत्पश्चात् कृतद्धिसमासाश्च इति सूत्रेण प्रातिपदिक संज्ञा कृते संज्ञायां कृतायां स्त्रीलिंग शब्दः सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपो लुकि भवति। एक देश विकृत मनन्यवत् इति न्यायेन पुनः सुपोत्पत्ति कृते तस्य ऋत्वे विसर्गे च मास पूर्वः इति रूपं सिद्धम्। साधु साधु।
अहं तत्पुरुष समास मध्ये सप्तमी तत्पुरुष समास विधायकं सप्तमी शौण्डैः इति सूत्रं व्याख्यानं द्विपदात्मकम् इदं सूत्रं सप्तमी इति प्रथमान्तं पदं शौण्डैः इति तृतीयान्तं पदम् अत्र समासः तत्पुरुषः सः सुपा विभाषा एते पदाः अनुवर्तन्ते एतानि पदानि एतानि तत्शब्द नपुंसकलिङ्गे एतानि पदानि अनुवर्तन्ते सूत्रार्थः अस्ति सप्तम्यन्तं पदं शौण्डादिभिः स्मर्त सुबन्तैः सह स्मस्यते यह विभाषा अधिकार कारणात् यह व्यवस्था वैकल्पिकः अस्ति वैकल्पिकी व्यवस्था अत्र उदाहरणम् अस्ति अक्षौण्डः अक्षेषु शौण्डः इति लौकिक विग्रहः अस्ति अक्ष सुप् शौण्ड सुः सु इति लौकिक विग्रहे कृते सुपो धातु प्रातिपदिकयोः इति सूत्रेण व्यक्ति लुक कृते सप्तमी शौण्डैः कृते कह रहे हो ना, तो विभक्ते ही लुकी कृते लुकी कृते तत्रापि सप्तमी योज्या लुकी कृते सप्तमी शौण्डैः इति सूत्रेण समास विधानं भवति अतः सप्तम्यन्तं पदम् अक्ष सुप् इति अस्ति तथा च शौण्ड सुप् इति शौण्ड सु इति शौण्डादि गणे पठितः शब्दः अस्ति तेन कारणेन अत्र समासः सप्तमी शौण्डैः इति सूत्रेण भवति शौण्ड इत्यस्य अर्थः अस्ति चतुरः तदनन्तरं प्रथमनिर्दिष्ट समास उपसर्जनम् इति सूत्रेण उपसर्जन संज्ञा कृते उपसर्जनं पूर्वम् इति सूत्रेण पूर्वप्रयोगः भवति सप्तमी प्रथमनिर्दिष्टं पदम् अस्ति सूत्रे सप्तमी इति सप्तमी निर्दिष्ट पदम् अस्ति अक्ष सुप् इति तस्य पूर्व प्रयोगः भवति अक्ष शौण्ड इति स्थितिः तदनन्तरम् एकदेश विकृत अनन्यवत् न्यायेन अतः सुविभक्ति आगच्छति तस्य ऋत् विसर्गे कृते अक्ष शौण्डः इति रूपं सूत्रं वर्तते तृतीया तत्कृतार्थेन गुणवचनेन तृतीया तत्पुरुष समास विधायकं सूत्रं वर्तते अस्मिन् सूत्रे अनेक पदानि सन्ति यथा तृतीया इति प्रथमान्तं पदं तत्कृता इति लुप्त तृतीयान्तं पदम् अर्थेन इति तृतीयान्तं पदं गुणवचनेन इति तृतीयान्तं पदं सूत्रस्य द्विविधम् अर्थं भवति प्रथमा अर्थः तृतीयान्तं तृतीयान्तार्थकृत गुणवचनेन सह समासः भवति किं तृतीयान्त गुणवचनं तृतीया इति करणार्थे भवति तृतीयान्त इति शब्दस्य अर्थः भवति करणरूपी तृतीया शब्दः समस्त पदस्य अर्थः भवति तृतीयान्त करणरूपी शब्देन कृताया गुणवचनं किं गुणवचनं कृतं गुणवचनं कृतं गुणवचनं किं गुणवचनं गुणम् उक्तम् इति गुणवचनं यथा चतुर्विंशति गुणम् उक्तवान् इति गुणवचनः गुणम् उक्तवान् इति गुणवचनं यथा चतुर्विध गुणेषु विभागः अपि एकः गुणः अस्ति यथा अर्थं वयं पश्यामः शाङ्कुलाय खण्डः शाङ्कुलाय कृतेन खण्डः शङ्कुलया खण्डः शङ्कुलेन कृतः खण्डः शाङ्कुलः खण्डः इत्यत्र शङ्कुलाय इति तृतीयान्तं पदं खण्ड इति प्रथमान्तं पदं शङ्कुलया इति तृतीयान्तार्थकृत गुणवचनं पदं भवति खण्डः अतः शङ्कुलाय इति तृतीयान्त पदस्य खण्ड इति गुणवचनेन सह समासः भवति समासविध कार्यं करोति रूपं साधयति शाङ्कुलः खण्डः तत्पुरुष समासस्य एकं सूत्रमस्ति चतुर्थी तदर्थार्थ बलिशुकहितरक्षिते बलिहितसुखरक्षिते अस्मिन् सूत्रे द्विपदम् अस्ति चतुर्थी इति प्रथमान्तं पदम् अर्थ बलिशुकहितरक्षिते इति तृतीयान्तं पदं सूत्रस्य अर्थः अस्ति चतुर्थ्यन्तस्याः तदर्थवाचकसमर्थसुबन्तस्य च अर्थ रक्षित शब्दाभिः सह समस्यते शब्दैः सह समस्यते अत्र तदर्थपदम् अस्मिन् सूत्रे तदर्थपदं दीयते अस्य किम् अर्थम् अस्ति तदर्थस्य अर्थम् अस्ति अस्य कः अर्थः अस्ति अस्य अर्थः अस्ति प्रकृतिविकृतिभावः अत्र एकः प्रश्नः जातः एकः प्रश्नः भवति अथवा एकः प्रश्नः जातः
अत्र एकः प्रश्नः जातः तदर्थस्य प्रकृतिविकृतिभाव अर्थस्य किं प्रयोजनम् अस्ति तर्हि अस्य उत्तरम् अस्ति तदर्थस्य तदर्थशब्देन प्रत्येक तदर्थस्य ग्रहणम् अभीष्टं नास्ति अपि तु प्रकृतिविकृतिभावशब्देन सह अर्थेन सह समासः अस्ति अस्य उदाहरणम् अस्ति प्रथमं प्रकृतिविकृति अस्ति इति कथं वदति अस्ति अत्र प्रकृतिविकृतिभावः किम् अस्ति यथा घटनिर्माणे मृत्तिका प्रकृतिः अस्ति तथा घटरूपा विकृतिः अस्ति उदाहरणम् अस्ति यूपाय दारु इति लौकिकविग्रहः यूपगे दारुषु इति अलौकिकविग्रहः अत्र यूपः इति विकृतिः अस्ति तथा दारु प्रकृतिः अस्ति अनयोः मध्ये समासः चतुर्थी समासः वर्तते मम विषयः अस्ति गोस्त्रियोरुपसर्जनस्य इति सूत्रव्याख्या अस्मिन् सूत्रे द्वे पदे स्तः गोस्त्रियो इति षष्ठ्यन्तं पदम् उपसर्जनस्य इत्यपि षष्ठ्यन्तं पदम् सूत्रेऽस्मिन् ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रात् ह्रस्वः प्रातिपदिकस्य इति पदद्वयम् अनुवर्तते अस्य सूत्रस्य गोशब्देन गोपदमेव ग्राह्यम् स्त्रियः इत्यस्य आशयः भवति स्त्रीप्रत्ययान्तशब्दाः गोस्त्रियोः अतः उपसर्जनस्य इत्यस्य अर्थः भवति एकविभक्ति च पूर्वनिपाते इति सूत्रलब्धा उपसर्जनसंज्ञा अतः अर्थः भवति गोशब्दस्य एकविभक्ति च निपाते इति सूत्रेण उपसर्जन संज्ञायाः अत्र प्रयोजनमस्ति गोस्त्री उपसर्जनस्य अथ च प्रथमा निर्दिष्टम् इत्यस्य उपयोगः कुत्र भवति तस्य यत्र पूर्वप्रयोगः उपसर्जनं पूर्वनिपाते अस्तु सूत्रार्थः भवति गोशब्दस्य अपि च स्त्रीप्रत्ययान्तशब्दस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वः स्यात् इति अस्य उदाहरणमस्ति अपदिशा इत्यस्य आकारस्य ह्रस्वीकरणम् अहमद्य समास प्रकरणे स्थित तत्पुरुष समास मध्ये अव्ययसमास विधायक प्रधान सूत्रम् अस्ति अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्था भावातया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति सूत्रस्योपरि व्याख्यानं दास्यामि। अस्मिन् सूत्रे द्विपदात्मकम् इदं सूत्रम् अव्ययम् इति प्रथमान्तं पदं पुनः विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्या संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोग पद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति सप्तमी बहुवचनान्तं पदम्। इदानीम् अस्मिन् पदे द्वन्द्वगर्भित कर्मधारय समास विद्यते स कीदृशं वयम् अव्ययं विभक्तिश्च समीपञ्च समृद्धिश्च अर्थाभावश्च अत्ययश्च असम्प्रति च शब्द प्रादुर्भावश्च पश्चाच्च यथा च आनुपूर्व्यं च योगपद्यञ्च सम्पत्तिश्च साकल्यश्च अन्तश्च इति विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्या संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोग पाद्य सादृश्य संपत्ति साकल्यान्त वचनाः साकल्यन्ताश्च ते वचनाः इति विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्या संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोग पाद्य सादृश्य संपत्ति साकल्यान्त वचनाः तेषु विभक्ति समीप समृद्धि वृद्ध्यर्था भावात्या संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वयोग पद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इति द्वन्द्वगर्भित कर्मधारय समास अस्ति। पाणिनिना सूत्राणां षड्धा विभज्यते षड्धा विभागः कृतः तेषु षड्विभागेषु एतत् सूत्रं विधिसूत्रम् अस्ति। पुनः अस्मिन् सूत्रे एका वार्ता अपि अस्ति अव्ययम् इति योगो विभज्यते अस्य फलप्राप्तिः किम् अस्य फलप्राप्तिः अपदिशा इत्यादि रूपाणां सिद्धिः अस्ति। पुनः अस्मिन् सूत्रे विभक्त्यादि षोडश अर्थेषु अपि समासः भवति। अद्य अहं विभक्त्यर्थे एकः उदाहरणम् अस्ति अधिहरि एकम् उदाहरणम् अस्ति अधिहरि अस्य लौकिकविग्रह हरौ इति पुनः अस्य अलौकिकविग्रह हरिङ्गि अधि इति अस्ति। पुनः अव्ययं विभक्ति इत्यनेन सूत्रेण समासे कृते समासत्वात् प्रातिपदिकसंज्ञा उपरान्ते विभक्ति लुक् कृते पुनः उपसर्जन संज्ञायां प्रथमानिर्दिष्टं समासम् उपसर्जनम् इत्यनेन सूत्रेण उपसर्जन संज्ञायाम् उपसर्जनं पूर्वम् इत्यनेन सूत्रेण उपसर्जन संज्ञकस्य पूर्वप्रयोगः। पुनः अस्माकं शब्दः अस्ति अधिहरि तदुपरान्ते पुनः एकदेश विकृतम् अनन्यवत् इति न्यायेन पुनः प्रातिपदिक संज्ञायां स्वाद्युत्पत्ति उपरान्ते अव्ययीभावश्च इत्यनेन सूत्रेण अस्य पदस्य अव्ययसंज्ञा उपरान्ते अव्ययादाप्यसुभः इत्यनेन सूत्रेण सुब्लुकी कृते अधिहरि इति। तत्पुरुष समास प्रकरणे
तत्पुरुष समास प्रकरणे षष्ठी विधायकं सूत्रमस्ति षष्ठी। अस्य सूत्रस्य अर्थः षष्ट्यन्तं सुबन्तं समर्थेन सुबन्तेन सह समस्यते। अस्य सूत्रस्य उदाहरणानि सन्ति राजपुरुषः, मनोविकारः, आत्मज्ञानं, सतसंगति इति। अहं राजपुरुषः इति रूपस्य सिद्धिं करोमि। राज्ञः पुरुषः इति लौकिकविग्रहे वाक्ये, राजनगस पुरुषसु इति अलौकिकविग्रहे वाक्ये। षष्ठी इति सूत्रेण समासे कृते समासत्वात् कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा, प्रातिपदिकत्वात् सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपो लुकि कृते राजन पुरुष इति जाते। राजन पदस्य नकारस्य नलोपः प्रातिपदिकान्तस्य इति सूत्रेण लुकि कृते राजपुरुष इति स्थिते। इत्यत्र षष्ट्यन्तं पदमस्ति राज और प्रथमान्तं पदमस्ति पुरुष। राज इत्यस्य प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण उपसर्जन संज्ञा, उपसर्जनं पूर्वम् इति सूत्रेण तस्य पूर्वप्रयोगे कृते राजपुरुष इति जाते। पुनः एकदेश विकृत मन्यन्यवत् इति न्यायेन पुनः सु उत्पत्तिः भवति। राजपुरुष सु इति जाते। सु इत्यस्य ऋतु विसर्गे प्रातिपदिक संज्ञा भवति। पुनः प्रातिपदिक संज्ञा भवति। राजपुरुष सु इति जाते। सु अनुबन्धलोप इत्यत्र ससुजुसो रु इति सूत्रेण राजपुरुष रु इति जाते। पुनः अनुबन्धलोप रकारस्य अवसान संज्ञा तदनन्तरं खरवसानयोर् विसर्जनीयस्य सह इत्यनेन विसर्गे कृते राजपुरुषः इति रूपं सिद्धम्। बढ़िया। पंचमी तत्पुरुष विधायकं सूत्रम् अस्ति पंचमी भयेन। अस्य सूत्रस्य अर्थः पंचम्यन्तं सुबन्तं भयेन भय शब्देन सुबन्तेन सह समस्यते। अस्य सूत्रस्य उदाहरणः चोरादभयम्। अस्य सूत्रस्य उदाहरणम् अस्ति चोरादभयम्, चोरभयम्। चोरादभयम् इति लौकिकविग्रहः, चोरा गसि भयसु इति अलौकिकविग्रहः। तदनन्तरं पंचमी भयेन इति सूत्रेण समासे कृते समासत्वात् प्रातिपदिक संज्ञायां कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा कृते। तदनन्तरं प्रातिपदिकत्वात् सुपो लुक्, सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपो लुकि कृते। तदनन्तरं प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रेण उपसर्जन संज्ञा कृते। उपसर्जनं संज्ञां तदनन्तरं उपसर्जनं पूर्वम् इति सूत्रेण पूर्व प्रयोग कृते। तो चोर इति शब्दस्य पूर्व प्रयोगः, चोर इति शब्दस्य पूर्व प्रयोगः भय, चोर भय इति एक देश विकृत मन्यवत् इति सूत्रेण पुनः प्रातिपदिक संज्ञायां स्वादु प्रातिपदिक संज्ञायां तदनन्तरं स्वादुत्पत्तिः चोर भय सु इति स्थिते। स्वादुत्पत्ति तदनन्तरं ऋत्व विसर्गः चोर भय इति रूपं सिद्धम्। ऋतु विसर्ग अत्र तु नास्ति भो, अत्र तु भयम् अस्ति। भयं तो अत्र किं? क्षम्यतां नपुंसकत्वात् सुस्थाने अतोम इति सूत्रेण अमादेशः कृते चोर भयम् इति रूपम् अमि पूर्व इति सूत्रेण पूर्व प्रयोगः कृते चोर भयम् इति रूपं सिद्धम्। यतो हि चोर भयम् इत्यत्र भय शब्दः नपुंसके अस्ति। नपुंसके लिंगम द्वन्द्व तत्पुरुषो इति रीत्या भय समासेपि इत्युक्ते चोर भयम् इत्यत्रापि नपुंसकलिङ्गं स्यात्। अतः अतोम इति सूत्रेण अमादेशः कृते अमि पूर्व इति पूर्व प्रयोग। पूर्णगुणसहितार्थसतव्यतव्यसमानाधिकरणेन अहम् अद्य अस्य सूत्रस्य व्याख्यां करोमि। पूर्व एक पदात्मकं षष्ठीनिषेधविधायकं सूत्रं पूर्णगुणसहितार्थसतव्यतव्यसमानाधिकरणेन इति सूत्रम्। पूर्णगुणसहितार्थसतव्यतव्यसमानाधिकरणेन इति तृतीयान्तं पदम् अष्टाध्याय्याम् उपर्युक्त सूत्रेभ्यः सः सुपः सुप समासः तत्पुरुषः षष्ठी तथा न इत्यासाम् अनुवृत्तयः अस्मिन् सूत्रे प्रवर्तन्ते। यत् तृतीयान्तं पदं तत्समस्तं तथा हि समासः। सुहिता अर्थो येषां ते सुहितार्थः अत्र बहुब्रीहि समासः। तथा च पूर्णञ्च गुणश्च सुहितार्थश्च सच्च अव्ययश्च तव्यश्च समानाधिकरणञ्च तेषां समाहारद्वन्द्वः पूर्णगुणसहितार्थसतव्यतव्यसमानाधिकरणं तेन पूर्णगुणसहितार्थसतव्यतव्यसमानाधिकरणेन अस्य सूत्रस्य वक्तव्यं मध्ये अव्ययः इति अव्ययं च अव्ययं च अग्रे तु उक्तं सर्वं समीचीनम्। अग्रे वदतु। अस्य सूत्रस्य अर्थः वर्तते पूर्णाद्यर्थैः सदादिभिश्च षष्ठीना समस्यते। अत्र पूर्णाद्यर्थैः अर्थात् पूर्णप्रत्ययान्तः गुणवाचक शब्दाः, तृप्तिवाचक शब्दाः तथा सदादिभिः अर्थात् तृप्तिवाचक शब्दैः सह समासः वर्तते। तृप्तिः कस्य अर्थः वर्तते? सूत्रे तादृशं किं पदं यस्य अर्थः तृप्तिः इति प्रदत्तः? सुहितार्थः इत्युक्ते तृप्त्यर्थः। सुहितार्थः इत्यस्य तृप्त्यर्थाः। तथा च सदादिभिः अर्थात् सत्संज्ञक तदन्तप्रत्यय अव्ययानि तव्यप्रत्ययान्त समानाधिकरणवाचक शब्दाः एतेषां सर्वेषां सुबन्त शब्दानां सह षष्ठ्यन्त समर्थ सुबन्तेन समासः न भवति। अस्य दृष्टान्तार्थं वयं द्रक्ष्यामः पूर्णप्रत्यय
अस्य उदाहरणं वयं द्रक्ष्यामः पूर्णप्रत्ययान्तस्य उदाहरणं यथा सतां षष्ठः सशब्दात् तस्य पूर्णे डत् इति सूत्रेण डत् भवति ततः परं प्रत्यय कतिपय चतुरां थुक् इत्यनेन प्रत्यये सट् कतिपय चतुरां थुक् इति सूत्रेण थुक् आगमः भवति सस्था आ इति जाते सस्था आ इति जाते सकारे थकारस्य योगे इष्टना इष्टु सूत्रद्वारा थकारः भवति ततः परं षष्ठी शब्दः निर्मितः षष्ठः शब्दः निर्मितः तो इदानीं षष्ठशब्दः पूर्णप्रत्ययान्तः पूर्णार्थक प्रत्ययान्तः भवति अतः षष्ठीसूत्रेण समासः न भवति षष्ठीसूत्रेण तु आदौ समासस्य प्राप्तिः किन्तु पूरणगुणश्वेतार्थ इति सूत्रेण न पूर्णार्थक प्रत्ययान्तः भवति पूर्णार्थक प्रत्ययान्तैः सह यदि षष्ठ्यन्तस्य समासः अस्ति चेत् सः समासः निषिध्यते अतः वाक्यमेव स्थायते तो सतां षष्ठ इत्यत्र सताम् इति षष्ठ्यन्तं पदं वर्तते तस्य षष्ठ इति पूर्णवाचक शब्देन सह समासः न भविष्यति तेन सतां षष्ठ विग्रहवाक्यस्य एव प्रयोगः भविष्यति न तु समासयुक्तस्य प्रयोगः। खट्वाक्षेपे इदं सूत्रं द्विपदात्मकं सूत्रम् अस्ति। खट्वा इति प्रथमान्तं पदं, क्षेपे इति सप्तमान्तं पदम्। अस्य सूत्रस्य सप्तम्यन्तं पदम्। अस्य सूत्रस्य अर्थः खट्वा प्रकृतिकं द्वितीयान्तं तान्त प्रत्ययान्त समर्थसुबन्तेन सह समस्यते यदि निन्दा अर्थगम्यमाने। अस्य सूत्रस्य उदाहरणं खट्वा रूढजाल्मा। अस्मिन् सूत्रे नित्यसमासः भवति। अनेन सूत्रेण नित्यसमासः भवति। यत्र कुत्र नित्यसमासः भवति तत्र स्थितिद्वयं स्तः स्थितिद्वयं भवति। यत्र खट्वां रूढो इति लौकिक विग्रहे अत्र अस्वपद पद अस्ति। अस्वपद विग्रह वाक्यमस्ति। अत्र यत्र अलौकिक विग्रहे असपद पद अस्ति तत्र समासः न भवति। किन्तु अलौकिक विग्रहे यदि स्वपद पद अस्ति तत्र समासः भवति। अलौकिक विग्रहे इति खट्वा अम् आरूढ अत्र खट्वाक्षेपे इति सूत्रेण समासः भवति। अनन्तरं कृत्तद्धित समासाश्च इति सूत्रेण अत्र प्रातिपदिक संज्ञा भवति। अनन्तरं सुबो धातुर प्रातिपदिकयो इति सूत्रेण अत्र सुविभक्ति लुक् भवति। अनन्तरं उपसर्जन संज्ञा भवति। खट्वा शब्द इति प्रथमा निर्दिष्टं पद अस्ति तस्य उपसर्जन संज्ञा भवति। यस्य कस्यापि उपसर्जन संज्ञा भवति तस्य पूर्वप्रयोगः भवति। तदनन्तरं एकदेशविकृतम् अनन्यवत् इति न्यायेन अत्र सुविभक्ति प्राप्तः ऋत्वविसर्ग कृत्वा खट्वा आरूढः इति रूपं सिद्धम्। अतः निन्दा कथं प्रतीयते? अलौकिक विग्रहे अत्र निन्दा अर्थस्य प्रतीतिः भवति। अलौकिक विग्रहे निन्दा अर्थः अत्र कीदृशः इत्युक्ते अत्र समस्तं पदं किं वर्तते? खट्वारूढ इत्यत्र निन्दा कथं वर्तते? खट्वारूढजाल्मा। निन्दा कथमस्ति? ब्रह्मचारिणां कृते खट्वारोहणं निषिद्धम्। अधीत्य स्नात्वा खट्वा आरोढव्य। संपूर्ण यदा अध्ययनं जातं दीक्षांत स्नानमपि जातं यथा गृहस्थाश्रमे यदा प्रवेशः तदा एव खट्वा आरोढव्या भवति। अतः एव निन्दा वर्तते ब्रह्मचारिणां कृते। एकं सूत्रं वर्तते अव्ययी भावे च काले। अस्मिन् सूत्रे त्रीणि पदानि सन्ति। अव्ययी भावे सप्तमी एकवचनं च इति अव्ययपदम्, अकाले सप्तमी एकवचनम्। अस्य सूत्रस्य अर्थः भवति सहस्य स्थाने सः स्यात् अव्ययी भावे न तो काले। सहस्य स्थाने सः भवति अव्ययी भाव समासे कालर्थे न भवति इत्यस्य उदाहरणं वर्तते सचक्रम। योगपद्य अर्थस्य उदाहरणमिदं। सचक्रम सूत्रे अकाले इति पदग्रहणं वर्तते। अकाले कालर्थे अस्य सूत्रस्य प्रवृत्तिः न भवति इत्यस्य उदाहरणं वर्तते सः पूर्वाण्णम्। पूर्वाण्ण इत्यस्य उत्तरपदे कालवाची शब्दः इत्यस्मात् कारणात् अत्र पूर्वाण्ण शब्दः कालवाची शब्दः वर्तते। इत्यस्मात् कारणात् अत्र सहस्य स्थाने सः न भवति। योगपद्य अर्थस्य उदाहरणं वर्तते सचक्रम। अत्र सहस्य स्थाने सः भवति इत्यस्य लौकिक विग्रहं वर्तते चक्रेण युगपत् इति लौकिक विग्रहे। अलौकिक विग्रहं वर्तते चक्रटा सः इति अलौकिक विग्रहः। अव्ययं विभक्ति समीप समृद्धि विरुद्धार्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथान पूर्वे योगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु इत्यनेन समासः विधीयते। कृतद्धित समासाश्च इत्यनेन प्रातिपदिकं सह चक्र इत्यनेन प्रातिपदिकं
प्रातिपदिकत्वात् विभक्तेः लुक् चक्र सुपोधातु प्रातिपदिकयोः इत्यनेन विभक्तेः लुक् भवति चक्र सह प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन उपसर्जन संज्ञा उपसर्जनं पूर्वम् इत्यनेन उपसर्जन संज्ञायाः पूर्वप्रयोगः चक्र स चक्र सह चक्र इति जायते। कस्य पूर्वप्रयोगः अत्र भवति? सहस्य पूर्वप्रयोगः सह चक्र इति। सह चक्र एकदेश विकृतमनन्यवत न्यायेन पुनः प्रातिपदिक संज्ञा सुविभक्तेः उत्पत्तिः भवति। अत्र नाव्ययी भावाद्दतों तु पञ्चम्याः इत्यनेन अम् भवति, सुस्थाने अम् भवति। सह चक्रम् इति जायते। अव्ययी भावे च काले इत्यनेन सहस्य स्थाने सह भवति, इत्यनेन सहस्य स्थाने सह सचक्रम् इति रूपं सिद्धम्। सहस्य स्थाने सह भवति, सह नहीं स भवति सचक्रम् इति रूपम्। जी जी। इदानीं भवद्भिः दृष्टम् अत्र कीदृशं वातावरणं वर्तते। अत्र अस्माभिः यत् पाठितं तत् सर्वं प्रायः छात्रैः समीचीनतया श्रावितमपि वर्तते। वस्तुतः इयमेव वर्तते भारतीय परंपरा। एतादृशी परंपरा पठनकाले अस्माभिः सर्वैः अपि अध्यापकैः आश्रणीया भवति और भवेत् इत्यपि। हर हर महादेव।